दशकं 2. नारायणाखिलगुरु भगवन्नमस्ते. सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्दा. श्रीहरये नमः. सूर्यस्पर्धिकिरीटमूर्ध्वतिलक प्रोद्भासि फालान्तरं कारुण्याकुलनेत्रमार्द्रहसितोल्लासं सुनासापुटं घण्डोद्यन्मगराभकुण्डलयुगं कण्डोज्ज्वलत्कौस्तुभं त्वद्रूपं वनमाल्यहारपटल श्रीवत्सदीप्रं भजे. केयूराङ्गतकङ्गनोत्तममः रत्नाङ्गुलीयाङ्कित श्रीमद्बाहुचतुष्कसङ्गतगधा शङ्कारिपङ्केरुहां काञ्चित् काञ्चन काञ्चिलाञ्चितलसत् पीताम्बरालम्बिनी आलम्बे विमलाम्बुजद्युतिपदां मूर्तिं तवातिच्छिदं यत्रैलोक्यमहीयसोऽपि महितं सम्मोहनं मोहनात् कान्तं कान्तिनिधानतोऽपि मधुरं माधुर्यधुर्यादपि सौन्दर्योतरतोऽपि सुन्दरतरं त्वद्रूपमाचर्यतोऽपि आश्चर्यं भुवनेन कस्य कुतुकं पुष्णाति विष्णो विभो. तत्तादृङ्मधुरात्मकं तव वपुः सम्प्राप्य सम्पन्मयी सा देवी परमोत्सुका चिरतरं नास्ते स्वभक्तेष्वपि तेनास्याभदकष्टमच्युत विभो त्वद्रूपमान्योन्यक प्रेमस्थैर्यमयाद चापलबलात् चापल्यवार्तोदभूत् लक्ष्मी तावकरामनीयकरुथै वेयं परेष्वस्तिरेति अस्मिन्नन्यदपि प्रमाणमधुना वक्ष्यामि लक्ष्मीपति. ये त्वद्ध्यानगुणानुकीर्तनरसा सक्ता हि भक्ता जना तेष्वेषा वसति स्थिरैव दयित प्रस्तावदत्ताधरा एवं भूतमन्योन्यथा न वसुधा निष्यन्द सन्दोहनं त्वद्रूपं परचित्रसायनमयं चेतोहरं शृण्वतां सद्यः प्रेरयते मतिं मदयते रोमाञ्चयत्यङ्गकं व्यासिञ्चत्यभिषीतबाष्पविसरैर् आनन्दमूर्छोद्भवैः एवं भूततया हि भक्त्यभिहितो योगः योगत्वयात् कर्मज्ञानमयात् पुरुषोत्तमतरो योगीश्वरैर्गीयते. सौन्दर्यैकरसात्मके त्वयु खलु प्रेमप्रकर्षात्मिका भक्तेर्निश्रममेव विश्वपुरुषैर्लभ्या रमावल्लभ. निष्कामं नियतस्वधर्मचरणं यत्कर्मयोगाभिधं तद्दूरेत्यफलं यथोपनिषद ज्ञानोपलभ्यं पुनः तत्त्वव्यक्ततया सुदुर्गमतरं चित्तस्य तस्माद्विभो त्वत्प्रेमात्मकभक्तिरेव सततं स्वाधीयसि श्रेयसी. अत्यायासकराणि कर्मपटलान् याचर्य निर्यन्मला बोधे भक्तिपथे तवाप्युचितता मायन्ति किं तावता क्लिष्ट्वा तर्कपथे परं तव वपुर्ब्रह्माख्यमन्ये पुनः चिद्धात्रत्वमृते विचिन्त्य बहुभिर्सिद्ध्यन्ति जन्मान्तरैः त्वद्भक्तिस्तु कथारसामृतजने निर्मग्नेन स्वयं सिद्ध्यन्ति विमलप्रबोधपदवी मक्लेश। मुक्तस्तन्वती सद्यसिद्धिकरी जयत्ययि विभो सैवासु मे त्वत्पद प्रेम प्रौढिरसाद्रधातृततरं वातालयादीश्वर। गोपिका जीवनस्मरणं गोविन्द गोविन्द। अत्यायासकराणि कर्मपटलान् याचर्य निर्यन्मला बोधे भक्तिपते।